नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् त्रयोविंशः सर्गः। उत्पाददर्शनम्। तस्मिन् याते जनस्थानाद् अशिवं शोणितोदकम् अभ्यवर्षन् महामेघः तुमुलो गर्दभारुणः निपेतुस्तुरगास्तस्य रथयुक्ता महाजवाः समे पुष्पचिते देशे राजमार्गे यदृच्छयां श्यामं रुधिरपर्यन्तं बभूव परिवेषणम् अलातचक्रप्रतिमं परिगृह्य दिवाकरं ततो ध्वजमुपागम्य हेमदण्डं समुच्छ्रितं समाक्रम्य महाकायः तस्थौ गृत्रसुदारुणः जनस्थानसमीपे तु समागम्य करस्वनाः विस्वरान् विविधान् चक्रुः मांसादा मृगपक्षिणः व्याजहृक्षप्रदीप्तायां दिशि वै भैरवस्वनम् अशिवं यातु दानानां शिवाघोरा महास्वनाः प्रभिन्नगिरिसङ्काशाः तोयशोणितदारिणः आकाशं ततनाकाशं चक्रुर्भीमा बलाहकाः बभूवतिमिरं घोरम् उद्धतं रोमहर्षणं दिशो वा विदिशो वापि न च व्यक्तं चकाशिरे क्षदजार्द्रसवर्णाभा सन्ध्याकालं विना भवम् करस्याभिमुखानेदुः तदा घोरमृगाकगाः कङ्गकोमायुगृत्रञ्च चुक्रुषुर्भयशंसिनः नित्या शिवकरा युद्धे शिवाघोरनिदर्शनाः नेदुर्बलस्याभिमुखं ज्वालोत्कारिभिराननैः कबन्धपरिकाभासः दृश्यते भास्करान्तिके जग्रागसूर्यं स्वर्भानुः अपर्वणि महाग्रगः प्रभाति मारुतः शीघ्रं निष्प्रभो बुद्धिवाकरः उत्पेदुच्च विना रात्रिं ताराकद्योदसप्रभाः संलीनमीनविहगाः नलिन्यशुष्कपङ्कजाः तस्मिन् क्षणे बभूवुच्च विना पुष्पफलैर्द्रुमाः उद्धूतच्च विना वादं रेणुर्जलधरारुणः वीचिकूची दिवाश्यन्त्यः बभूवुस्तत्र शारिकाः उल्काचाभिसनिर्गादा निपेतुर्घोरदर्शनाः प्रचचालमही सर्वा सशैलवनकानना करस्य चरदस्तस्य नर्दमानस्य धीमतः प्राकम्पदभुजः सव्यः स्वरच्चास्यावसज्जत सहस्रा सम्पद्यते दृष्टिः पश्यमानस्य सर्वतः ललाटे चरुजा जाता न च मोहान्यवर्तत तान् समीक्ष्य महोत्पादान् उत्थितान् रोमहर्षणान् अब्रवीद् राक्षसान् सर्वान् प्रहसन्स करस्तदा महोत्पादानिमान् सर्वान् उत्थितान् घोरदर्शनान् न चिन्तयाम्यहं वीर्याद् बलवान् दुर्बलानिव तारा अभिशरैस्तीक्ष्णैः पातयामि नभस्थलाद् सभीमवेगा समराभिकामां महाबला राक्षसवीरसेना तौ राजपुत्रौ सहसाप्युपेदा मालाग्रहाणामिव चन्द्रसूर्यौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे उत्पाददर्शनं नाम त्रयोविंशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।